पुष्पाण्यं ओं दुर्गामृतस्यन्मास्योऽन्तस्वरूपे सौभाग्यसन्ततिकर सर्वकार्यक्षोभणाः अश्वत्थोऽसं प्रचोदं पञ्चमङ्गायिकाः सर्वकर्मशोभनाः फलेन कृतं सर्वं त्रैलोक्यसचराचरं कलशेष्मिन् क्षिपामिदं सर्वकर्मफलप्रदम् अनकं पुरुषं नीलं पद्मरागोपमौक्तिकम् एतानि पञ्चरत्नानि कुपेशं पुष्पाम्यहं सितं सूक्ष्मं शुभं वर्षमीशानादे प्रेम सदा वासुदेवं ब्रह्म पूर्णपात्रं दिवन्ति देवतास्थापयम कलशस्थापयाम्यहं वर्णं पाशसञ्जयादामधीश्वरम् अपां पतिं वन्दे मकरवाहनम् अस्मिन् कलशे वर्णं साङ्गं सपरिवारं सायुधं चक्रम् आवाहयामि अग्निवायु सूर्य प्रजापतये नमः सर्वोपचारार्थे अक्षतां समर्पयामि। वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मंगलं भगवान विष्णु मंगलं गरुडध्वजा मंगलं पुंडरीकाक्ष मंगलाय तनो ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ. ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ. ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿರಿ, ಹಂಗೆ ಶೇರ್ ಮಾಡಿರಿ, ಲೈಕ್ ಮಾಡಿರಿ, ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ. ಮುಂದಿನ ನೋಟಿಫಿಕೇಷನ್ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪದ ಕ್ಲಿಕ್ ಮಾಡಿರಿ. ಓಂ ಕಲ್ಯಾಣಾಯುತ ಪೂರ್ಣಚಂದ್ರವದನಾಂ ಪ್ರಾಣೇಶ್ವರಾನಂದಿನೀಂ ಪೂರ್ಣತರಾಂ ಪರೇಶ ಮಹಿಷೀಂ ಪೂರ್ಣಾಮೃತಾಸ್ವಾದಿನೀಂ ಸಂಪೂರ್ಣಾಂ ಪರಮೋತ್ತಮಾಮೃತಕಲಾಂ ವಿದ್ಯಾವತೀಂ ಭಾರತೀಂ ಶ್ರೀಚಕ್ರ ಪ್ರಿಯಬಿಂದುತರ್ಪಣ ಪರಾ ಶ್ರೀರಾಜರಾಜೇಶ್ವರೀ ಶ್ರೀರಾಜರಾಜೇಶ್ವರೀ ಏಕಾರಾದಿ ಸಮಸ್ತ ವರ್ಣ ವಿವಿಧ ಕಾರ್ಯೈಕ ಚಿದ್ರೂಪಿಣೀ ಚೈತನ್ಯಾತ್ಮಕ ಚಕ್ರರಾಜ ನಿಲಯ ಚಂದ್ರಾಂತ ಸಂಚಾರಿಣೀ ಭಾವ ಭಾವ ವಿಭಾವಿನೀಂ ಭವಪರಾಂ ಸದ್ಭಕ್ತಿ ಚಿಂತಾಮಣೀಂ ಶ್ರೀಚಕ್ರ ಪ್ರಿಯಬಿಂದುತರ್ಪಣ ಪರಾ ಶ್ರೀರಾಜರಾಜೇಶ್ವರೀ ಈಹಾದಿಕ್ಪರಯೋಗಿ ವೃಂದ ವಿದಿತಾಂ ಸ್ವಾನಂದಭೂತಾಂ ಪರಾಂ ಪಶ್ಯಂತೀಂ ತನುಮಧ್ಯಮಾಂ ವಿಲಸಿನೀ ಶ್ರೀವೈಖರಿ ರೂಪಿಣಿ ಆತ್ಮಾನಾತ್ಮ ವಿಚಾರಿಣೀಂ ವಿವರಗಾಂ. विद्यां त्रिबीजात्मिका श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी लक्ष्यालक्ष्यनिरीक्षणां निरुपमां रुद्राक्षमालाधरां त्र्यक्षार्धाकृतिदक्षवंशकलिकां दीर्घाक्षि दीर्घस्वरां भद्रां भद्रवरप्रदां भगवतीं भद्रेश्वरीं मुद्रिणीं श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरीं ह्रीं बीजागतनादबिन्दुभरिताम् ओङ्कारनादात्मिकाम् ब्रह्मानन्दघनोदरीं गुणवतीं ज्ञानेश्वरीं ज्ञानदाम् इत्याज्ञाकृतिनीं महीं गतवतीं गन्धर्वसंसेविताम् श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी हर्षोन्मत्तसुवर्णपात्रभरिताम् पीनोन्नतां घूर्णिताम् हुङ्कारप्रियशब्दजालनिरताम् सारस्वतोल्लासिनीम् सारा सारविचारचारुचतुरां वर्णाश्रमाकारिणीम् श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वेषाङ्गविकारिणीं सकरुणां सन्नादिनीं नादिनीं संयोगप्रियरूपिणीं प्रियवतीं प्रीतां प्रतापोन्नताम् सर्वान्तर्गतशालिनीं शिवतनु सन्दीपिनीं दीपिनीं श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरीम् कर्माकर्मविवर्जितां कुलवतीं कर्मप्रदां कौलिनीं कारुण्याम्बुधि सर्वकामनिरतां सिन्धुप्रियोल्लासिनीं पञ्चब्रह्मसनातनासनगतां गेयां सुयोगान्विताम् श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी हस्त्युत्कुम्भनिभस्तनद्वितयुतः पीनोन्नतां दानताम् हाराद्याभरणां सुरेन्द्रविनुतां शृङ्गारपीठालयाम् योन्याकारक योनिमुद्रितकरां नित्यां नवार्णात्मिकाम् श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी लक्ष्मीलक्षणपूर्णभक्तवरदां लीलाविनोदस्थिताम् लाक्षारञ्जितपादपद्मयुगलां ब्रह्मेन्द्रसंसेविताम् लोकालोकितलोककामजननीं लोकाश्रयाङ्कस्थिताम् श्रीचक्र प्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरीम् ह्रींकाराश्रितशङ्करप्रियतनुं। श्रीयोगपीठेश्वरी माङ्गल्यायुतपङ्कजाभनजनां माङ्गल्यसिद्धिप्रदाम् कारुण्येन विशेषिताङ्गसुमहालावण्यसंशोभिताम् श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी सर्वज्ञानकलावतीं सकरुणां सर्वेश्वरीं सर्वगाम् सत्यां सर्वमयीं सहस्रदलजां सत्त्वार्णवोपस्थिताम् सङ्गा सङ्गविवर्जितां सुखकरीं बालार्ककोटिप्रभाम् श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरीम् कादिक्षान्तसुवर्णबिन्दुसुतनुं सर्वाङ्गसंशोभिताम् नानावर्णविचित्रचित्रचरितां चातुर्यचिन्तामणिम् चित्रानन्दविदायिनीं सुचपलां कूटत्रयाकारिणीम् श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरीम् लक्ष्मीशानविधीन्द्रचन्द्रमुकुटाद्यष्टाङ्गपीठाश्रिताम् सूर्येन्द्वग्निमयैकपीठनिलयां त्रिस्तां त्रिकोणेश्वरीम् गोप्त्रीं गर्वनिगर्वितां गगनगां गङ्गा गणेशप्रियाम् श्रीचक्रप्रियबिन्दुतर्पणपरा श्रीराजराजेश्वरी ह्रीं कूटत्रयरूपिणीं समयिनीं संसारिणीं हंसिनीं वामाचारपरायिणीं सुकुलजां बीजावतीं मुद्रिणीं कामाक्षीं करुणार्द्रचित्तसहितां श्रीत्रिमूर्त्यम्बिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् या विद्या शिवकेशवादिजननी या वै जगन्मोहिनी या ब्रह्मादिपिपीलिकान्तजगदानन्दैक सन्दायिनी या पञ्चः प्रणवाद्विरेफनलिनी या चित्कलामालिनी सा पायात् परदेवता भगवती श्रीराजराजेश्वरी। इति श्रीराजराजेश्वरे मन्त्रस्तवराजः सम्पूर्णम्। ॐ स्वस्ति।